ओम ब्राह्मणाशमुखो मासिक भावनंगित उरुतशतपशं शूद्रो जायत स्वाहाय नमः कृष्णाय नमः कृष्णाय नमः। ॐ जज्ञे जगपदचन्द्र देवस्थानि धर्मैव शान देहनाकमहिमशतं चन्द्र पूर्वशास्त्र सन्धि देवा स्वाहाय नमः कृष्णाय नमः। ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनादिरादि गोविंद सर्व कारण कारणम स्वाहाय नमः कृष्णाय नमः। ॐ चिन्तामणि प्रकर्षत्मसुकल्प वृक्ष लक्षादिति सुश्रुतवीर विवलयन्तं लक्ष्मी सहस्रत संप्रसेपमानं गोविन्दमधिपुरुषं तमहं भजामि। स्वाहाय कृष्णाय नमः। ॐ वेणुकनन्दमलविद्यदयालदक्षं वर्णावतं शमशिदम्बुजसुन्दराङ्गं गन्धर्वकोटिकमणीयविशेषशोभां गोविन्दमधिपुरुषं तमहं भजामि। स्वाहाय कृष्णाय नमः। ॐ वेणुकनन्दमलविद्यदयालदक्षं वर्णावतं शमशिदम्बुजसुन्दराङ्गं गन्धर्वकोटिकमणीयविशेषशोभां गोविन्दमधिपुरुषं तमहं भजामि। स्वाहाय कृष्णाय नमः। ॐ अङ्गानि दश सकलेन्द्रविन्ति मन्ति पश्यन्ति मन्ति कलयन्ति चिरं जगन्ति आनन्द चिन्मय शतचल विग्रहस्य गोविन्दमधिपुरुषं तमहं भजामि। स्वाहाय कृष्णाय नमः। ॐ अद्वैत अच्युतमणादिमनन्त रूपमात्तं पुराणं पुरुषं नवरं चौगुणं च विदिश दुर्लभमधुलो भक्तो गोविन्दमधिपुरुषं तमहं भजामि। स्वाहाय कृष्णाय नमः। ॐ प्रभाञ्जन सुनीत भक्तिर्विलोचनेन शङ्कसदैवरिदेशु विलोकयन्ते जंशं शूद्रमचिन्त गुणरूपस्वरूपं गोविन्दमधिपुरुषं तमहं भजामि। स्वाहाय कृष्णाय नमः। ॐ स्वाहाय विष्णवे नमः। ॐ स्वाहाय अच्युताय नमः। ॐ स्वाहाय नारायणाय नमः। ॐ स्वाहाय मनुवाय नमः। ॐ संसार सागर नाथ पुत्रमिन्द्र ज्ञानमनः गोप्तारो मे जुवामेव प्रपन्नमय वन्दनो स्वाहाय कृष्ण पमिदं नमः। ॐ गुरुर्ब्रह्मा कष्टसत्यमादरं मंगिष्यमत्सदं दशतिरासितरजेवसु। ॐ गुरुर्ब्रह्मा विष्णुशिखिनामाप्तचरिता नमः शतां ॐ शान्ति ॐ शान्ति ॐ शान्ति ॐ गौ शान्ति ॐ अन्तरिक्षं शान्ति ॐ पृथिवीं शान्ति ॐ आपः शान्ति ॐ वायुः शान्ति ॐ तेजः शान्ति।